तदिष्णाद्यपरहं सदा वस्यन्ति सूरयाः दिवीव चक्षुराजद्भिप्रासो विपन्यवोचाग्रवाकं तस्समिन्दति निष्णाद्यपरहं पदकं पर्याप्त्यानन्तराजाय सर्वस्तोमोदिरात्तमोत्तमभवद्भवति सर्वस्याप्ते सर्वस्य दीप्ते सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय कल्याणतये नतयेत्यां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी समिद्धमालोकसुप्रं विप्रमसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसान् मोहनरूपाय पुण्यश्लोकाय मङ्गलम्। विश्वामित्रान्तरङ्गाय विकिरानगरीपते वाग्यानां तद्विष्णाद्यपरहं पदकं सदा वस्यन्ति सूरयाः दिवीव चक्षुराजद्भिप्रासो विपन्यवोचाग्रवाकं तस्समिन्दति निष्णाद्यपरहं पदकं पर्याप्त्यानन्तराजाय सर्वस्तोमोदिरात्तमोत्तमभवद्भवति सर्वस्याप्ते सर्वस्य दीप्ते सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय कल्याणतये नतयेत्यां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी समिद्धमालोकसुप्रं विप्रमसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसान् मोहनरूपाय पुण्यश्लोकाय मङ्गलम्। विश्वामित्रान्तरङ्गाय विकिरानगरीपते वाग्यानां तद्विष्णाद्यपरहं पदकं सदा वस्यन्ति सूरयाः दिवीव चक्षुराजद्भिप्रासो विपन्यवोचाग्रवाकं तस्समिन्दति निष्णाद्यपरहं पदकं पर्याप्त्यानन्तराजाय सर्वस्तोमोदिरात्तमोत्तमभवद्भवति सर्वस्याप्ते सर्वस्य दीप्ते सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय कल्याणतये नतयेत्यां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी समिद्धमालोकसुप्रं विप्रमसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसान् मोहनरूपाय पुण्यश्लोकाय मङ्गलम्। विश्वामित्रान्तरङ्गाय विकिरानगरीपते वाग्यानां तद्विष्णाद्यपरहं पदकं सदा वस्यन्ति सूरयाः दिवीव चक्षुराजद्भिप्रासो विपन्यवोचाग्रवाकं तस्समिन्दति निष्णाद्यपरहं पदकं पर्याप्त्यानन्तराजाय सर्वस्तोमोदिरात्तमोत्तमभवद्भवति सर्वस्याप्ते सर्वस्य दीप्ते सर्वमेव।